కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికల్ని, ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం, సహ పరివారాణాం, సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహంకారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు. हरि ओम. ओम नमः ससे नमः सरस्वते नमः सखीनां ब्रगानां चक्षुषे नमो दिवै नमः पृथिव्यै सप्रभामे गोपाय एत्सभ्यः सुवासः ताळिन्द्रियावतः कुरु सर्वमायुर्वासदां सर्वेभ्यः श्रीवैष्णवेभ्यो नमः. शुक्लांबरधरं विष्णुं शिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ति. यस्य दरदवक्त्राद्याः पार्षद्याः प्रशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनन्दमाश्रे. श्रौतस्मार्तादिकं कर्मणिखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विघ्नसे नमः. श्रुतिस्मृतिनिधि पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीविघ्नोर्नवम्. ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यम् ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. देवमा भोज्योतिरसां तं ब्रह्म भूर्भुवस्वरम् अस्यां शोधोऽस्ते देवस्योतो नारायणस्य श्रियः पदेभ्योत्तमस्य श्रीभुवनीलासमेतस्य श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिधिपरिस्ना सर्ववृत्तं शान्तत्वं स पुण्यावाचकर्मनिष्यन् आदौ निर्विघ्नं समाप्यर्थं विश्वक्सेनाराधनं तदङ्गपूर्वे करकाराधनं करिष्ये. ओं धारा सप्तश्रमांशेषु सरस्वरस्वरूर्देषु अपोभिरण्णन् प्रतिपादेश्ये गुरुनामृतां चरकं शर्म इदमापस्वा शुतमा शान्ता शान्तमा शुभा शुतमा पूता पूतमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृतां तरसाः पूता ब्रह्म पवित्रेण पूता सूर्यसरस्वती आपो वायुं सर्वं विश्वा भूतान्यवः प्राणावापः पशुवापो नमापः सम्राडापः विराडापः स्वराडापः छन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्यापो सत्यमापः सर्वादेवतापो भूर्भुवः स्वरापोम्. अस्मिन् कुम्भे गंगा सरित्रावाहयामि. एतेषु संवरणे सहस्रमज्ञाः पाठाभिधाः पुत्र तेभ्यो नृसतोदविष्णुर्श्वे देवां जतमतस्तस्य वरुणमावाहयामि. प्रेयसमावाहयामि. रक्ताम्बरधरमावाहयामि. यादस्मृतिमावाहयामि. वरुणाय नमः. वरुणस्येदमासनम्. वरुणाय नमः. इदं पाद्यं समर्पयामि. इदमर्घ्यं समर्पयामि. इदमाच्यं समर्पयामि. एतेभ्यो स्तोत्रत्रयाभरण उपपीठपुष्पगन्धधूपदीपालङ्कारार्थाः इमे अक्षताः सर्वोपचाराः. सर्वतीर्थेनं पुण्यं पावनं सर्वकारणं विष्णुपादोद्धं शुद्धं सर्वमङ्गलदायिना करिष्यमानसकर्मणा निर्विघ्नेन समाप्यर्थं विश्वक्सेनाराधनं करिष्ये. विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं ज्याप्तिं सङ्केतं पुष्परथवाहनं पूर्वाषाढोद्धं देवं दक्षिणाङ्कमच्चेत्. आग्नेयोस्माद्दामेत्वाश्चेदात्तं एतोत्सम्भो
वैराजन्ते सुतन्निधत्तां वृक्षां दिशोपदानाम्नादि यामे सुस्तान् दन्दान् दातु ओं भूः पद्माकरण्डले सक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्तत्नीं सूत्रतीमावाहयामि वामेज्यामावाहयामि तत्तत्नीं सक्सेन स्वेदमासनं विसक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमार्घ्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विसक्सेन स्मृता राजा भगवान् सर्वकरुणा तस्मान् ज्ञानं वासेत कर्मणान् विघ्नशान्ते आरम्भे करुणान् पुष्टे विज्ञानान् प्रसमाप्य कुर्यात् स्वर्वारस्य सक्सेन स्वपूजनं भगवद्ब्रह्मनाथः पुण्यः पुण्यां वाचयिष्ये ओं वाचतां सपुण्याहं करोमि गुरुश्वास्तप्रोक्षतमस्तु प्रजापति प्रियतां प्रेतां भगवान् प्रजापति शाम्यन्तु घराणि शाम्यन्तु वापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घराणि शाम्यन्तु वापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घराणि शाम्यन्तु वापान् शाम्यन्तु वायुदेः शुभानि वर्धन्तां वर्धन्तां शुभानि ओं मतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुचक्रमे त्रयधानदेवतौ समूढमस्वागुं सुरे त्रीणि पदाभिचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि पश्येतो वृतानि वस्तुसि इन्द्रस्य जसखाः तद्विष्णोः परमं पदं सदा संसूर्यः दिवि वचक्षुराततं तद्विप्रासो पुण्यवोचार्धवागं तत्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदा सरस्य प्रेम सुदे द्रविणोदा वीरविदर्शन्नो द्रविणोधारास्ति दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्कर्वितोपविशं यदा वै सूर्यपतयति यत् नक्षत्रं नयति यावत् तत् सूर्यागच्छेति यत्तदेन्यं पश्येति तावत् गुरुदेत्कार्ये स्यात् पुण्याः एव गुरुते ओं भूः अतिपुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिला परिवेशना श्रोतन्त्रपरिशुद्धं शान्ततं सपुण्यावाचरुणि पुण्यां ब्रन्तो अब्रन्तो पुण्यां करुणोऽस्तु करुण पुण्यां ब्रन्तो अब्रन्तो पुण्यां करुणोऽस्तु करुणा पुण्यां ब्रन्तो अब्रन्तो पुण्यां करुणोऽस्तु स्वस्तिरीन्द्रोर्धस्वास्नः पूषा श्वेदाः स्वस्तिनस्तार्क्ष्वरिष्णेमि स्वस्तिनो बृहस्पतिर्ददातु ओं भूतिपुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिला परिवेशना श्रोतन्त्रपरिशुद्धं शान्ततं सपुण्यावाचरुणि स्वस्तिं ब्रवन्तो ब्रवन्तु करुणे स्वस्ति करुणस्तिं ब्रवन्तो ब्रवन्तु करुणे स्वस्ति कर्मणा स्वस्तिं ब्रवन्तो ब्रवन्तु करुणे स्वस्ति वृद्ध्यास्मव्यनं स्वां सद्यां तन्देवं मित्रदेनोऽस्तु अनुराधान् हंसा वर्धयन्तः सञ्जीवं सदस्वीराः ओं भूतिपुरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिला श्रोतन्त्रपरिशुद्धं शान्ततं सपुण्यावाचरुणि वृद्धिं ब्रवन्तो ब्रवन्तु कर्मरुद्धतां कर्मवृद्धिं ब्रवन्तो ब्रवन्तु कर्मरुद्धतां कर्मवृद्धिं ब्रवन्तो ब्रवन्तु कर्मरुद्धतां वृद्धिः समृद्धिः पुण्या समृद्धिः आपोहिष्ठामय भोस्थान उज्जेदादनां हेरणाय चक्षे योपस्वतमर्धस्तस्य भार्यतेनावश्तिर्मात्रः तस्मार्गमाभोश्चक्ष्याय जन्मता आपो जनेयथा जनः हिरण्यवर्णाश्च पावकायाश्च जातः कस्य भोजास्चन्द्रः अग्निया गर्भं दद्रे विरूपास्तान् आपसकृत्यो न भवन्तु पवमानस्वर्जनः पवित्रेण विचर्षिणि यः पोता समनात्मा पणन्तमादेव जनाः पणन्तमनवो धिया पणन्त विश्वायुवः जातवेदः पवित्रवति पवित्रेण पुनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा कदगुम्रणु यत् पवित्रमक्षसि अग्ने वेदमन्तरा ब्रह्मतेन पुनीमहे भाभ्यान् दिवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागाहाति यस्यै बह्वे स्तनमा पितपृष्टाः ते आमदन्तस्तमार्जेषु वयग्गुस्यां पतिहरीणां वैश्वानुरोरस्भिर्मापनातु वातः प्राणेने श्रोमि अभूः द्यावापद्वीपैसापयोभिः वृतापरियज्ञे मापनीतां बृहद्भिस्वितस्रुभिः वरिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा पुनता येनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संवृतमसु सर्वगं समोदमश्नाति स इदं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संवृतमसु तस्मै सरस्वती दुहे क्षीरकं सत्पर्मदोदकं पावमानी स्वस्तेनीः सुदुगाहि पयस्वतीः ऋषिभिः संवृतवसः ब्राह्मणे समृतं हितं येन देवाः पवित्रेण आत्मानं प्रदेस्ताः तेन सहस्रधारेण पावमान्यः पुनन्तमां प्राजापत्यं पवित्रं शतोद्यामुगं हिरण्मयं तेन ब्रह्मविदा वयं पूतं ब्रह्म पुनीमहे इन्द्रस्सुनीति सहमाप्नातु सोमस्वस्त्यावृणसमीक्षा यमो राजा प्रमणाभिः पुनात्मा जातवेदामूर्जयन्त्वाप्नातु तच्छयोरावृणीमहे गाते यज्ञाय गाते यज्ञमते दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगात् भेषजं शन्नो स्ततिपदे षण्चतुष्पदे ओं शान्ति शान्ति शान्तिः
प्राच्याहान्ति देवार्तुजा मार्जयन्तां दक्षिणाजां दस्मासाः पुत्रा मार्जयन्तां प्रतीच्यां दशग्रहाः पशवः मार्जयन्ताम् उदीच्यां दिशा भोषदेव वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां यज्ञसंवत्सरो यज्ञमतिर्मार्जयन्ताम् अथो धराधरे नागेभ्यो मार्जयन्ताम् वास्तोष्पदे प्रजानि यस्मान् स्वावेषु अनुमीव भवानः यत्ते महे प्रजन्नो शश्वत्सने दत्तवदे सन्तस्पदे वास्तोष्पदे शक्मया सकं सदाते सक्षीमहि शरण्या गातुमत्याः आवक्षेमोदयोगे वृन्नो यूजं पातस्तस्तवे सधानः अमीवः वास्तोष्पदे विश्वारूपाण्याभिषण्णे सखा सेवयेदिनः अनोरणीयान् महतो महीयान् आत्मा गुहायां नीतो सजन्तोः तमः कदम्बस्य वीतशोको धातुः प्रसादान् महिमानमीशं सप्तः प्राणाः प्रभवन्ति सप्ताः सप्ताच्च समितः सप्तजिह्वाः सप्त इमे लोकाय चरन्ति प्राणाः गुहास्यां निहिताः सप्त सप्ता अतः समुद्राग्रे यत्सर्वेत्सान्ते सिन्धवस्तरूपाः अतश्च विश्वावोषधयोरसाश्चतेनेषु भूततिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवी कवीनां ऋषिर्विप्राणां वैश्वा मृगाणां वरुणान्माय सक्सेनान्मा पुनः पाद्याजं सर्प्यामि वरुणान्माय सक्सेना यथा वासा गुणभरणवेदयान् ताम्बूलं सर्प्यामि सुवर्णपुष्पक्षणान् स्वाप्यामि शोभनार्थं क्षेमाय पुनरागमनाय च वैवाहिकोत्सकर्माङ्गं प्रतिसर देवतापूजाञ्च करिष्ये ओम षण्णो दत्तान्तोर्जत्तां स्वयं भरग्रीं तीं ताया नागराजमावाहयामि सहर्षेषमावाहयामि शेषमावाहयामि अनन्तमावाहयामि प्रसरदेवताभ्यो नमः इदमासनम् इदं पाद्यं समर्पयामि इदमग्निं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि हरिः ओम स्वस्ति नः वेदामश्विनाभगः स्वस्ति देवेर्नर्वणः
స్వస్తి భూషాం సర్వదాతన స్వస్తి ద్యావాః పృథివీశ్చేతనాః స్వస్తయే వాయుం బభ్రామే సోమం స్వస్తి భువనస్యస్పతి బృహస్పతిం సర్వగణం స్వస్తే స్వస్తే ఆదిత్యాసో భవంతునః విశ్వే దేవానో అద్యా స్వస్తే వైశ్వానరో వసరగ్ని స్వస్తే దేవావంత్రివ స్వస్తే స్వస్తినో రుద్రః పాత్వమసః స్వస్తి మిత్రావరుణా స్వస్తి పథ్యరేవతి స్వస్తిన ఇంద్రశ్చ అగ్నిశ్చ స్వస్తినో ఇదే కృధి స్వస్తి పంథామనితిరేమ సూర్యాచంద్రమసామివ పునఃతాఘ్నతా జానతా సంగమేమహి స్వస్తే నంతార్క్షమరిష్టనేమి మహద్భూతం వాయుసం దేవతానాం అసురఘ్నమింద్రాసకం సమత్సు బృహద్సోనావ వారుహేమ అంహోం చ మాంగిర సంజయం చ స్వస్త్యాత్రేయం మనసా సాక్షం ప్రేతపానిశరణం ప్రపద్యే సుసం బాధేశ్వయన్నోస్తు శుభగం శుభం.
इदं विष्णुर्चक्रमे त्रेधाने देवतं तमोढमस्य भागं सरे विष्णु सर्वेषामधिपतिः परमः पुराणः परो लोकामैदो दात्तन् भवते भवाय रक्षाबन्धनसमुहूर्तोऽस्ति महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु भयंकरा श्रिये जात श्री आनिर्याय श्री अंबयो चरित्रिभ्यो दादी श्री अंबसानामृतत्वमायन् भवन्ति सत्या समिधां दद्रौः श्रीदेव्यै नमः रक्षाबन्धनसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु विजेन्द्रः पुरयेतनस्तस्तदा भयङ्करः मेदिनी देवी वसुन्धरी स्यात् सा देवी वासवी ब्रह्मवर्चः पितॄणां श्रोत्रं जन्म भूदेव्यै नमः रक्षाबन्धनसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु स्वस्तिदा विशस्पतिरुद्रहामतावसी ऋषेन्द्रः पुरयेतनस्तस्तदा भयङ्करः विष्णुर्मां रक्षत चक्रदोर्धन्दनः पूर्वकं शक्तिर्दक्षिणम् अपरङ्गदोदि जीर्णदगोदस्ताहादि वासुगिरन्तरे सुरेस्त्राः विघ्नो विघ्नायीशो प्रसादादिन्द्रभयात् दुःखात् यमो वरुणो विक्रमात् कुबेरोत्पक्षार्थी सर्वाभ्यः पुनाभ्यः सम्यक् मनसा सर्वे रक्षन्तु ओं भूः तिवरोत्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आघारहोमकर्म ऋष्ये ओं ये तन्विन्द्रं स्वाहां शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाः रुद्धांशं शुद्धाचैर्वाहान् मुक्तु मयि देवा द्रविणमायजन्तां मय्यासिरस्यावतारां तन्वासुविराः मह्ये जन्तुव्यान् हव्यान् गोत्रसत्यां नृतमेऽस्तु ये नामानिकाहं गतमच्चनाः जातवेद भुवनश्रेत अग्निमश्वत्था देव्यवागं समीगर्भाजने अन्व्योमि अभूः घृतः पदिको घृतयोन्रग्नि घृते समिद्धो घृतमस्यान्नम् आयुप्रियाङ्ग्रीमस्मादेहस्तदीदेनोद्रोणे अयदेन्मन्यस्वानुदेन्मन्यस्वासरस्तेन्मन्यस्वा देवसवितप्रसव ब्रह्मजज्ञानपदम्बसाध्वीमस्रज वेनावः सबुद्ध्यामासविष्टासश्चनमतस्वः ब्रह्माणमावाहयामि प्रजातिमावाहयामि पितामहमावाहयामि हिरण्यगमावाहयामि ब्रह्मस्येदमासनं सोमोधेनुगं सोममावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावद्यतन्नागसुविशेषमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रैवं यज्ञं यजमांशते ओं प्रोक्ष सोम प्रोक्षिष्यामि
लोकयज्ञं देवतावध्यतनागस्तुष्टेजमानोऽस्तु सप्तर्षीनागं सुधामित्रलगतत्रिवं ओम प्रोक्ष पवित्रेः स्तो वैष्णव्येस्तो अग्नेयेस्तो वायुभूतेस्तो विष्णोर्मनसा भूतेस्तो अग्निस्वभावनेस्तः परशरपवित्रेः स्तो वैष्णव्यो देवसविधा प्रसव पुनः त्वच्छिद्रेण पवित्रेण वसोत् सूर्यसरस्मेराभो देवीरग्रे नेताग्रे अग्निमतिं दत्त युष्माणीन्द्रवणुत्तूर्ययुजमन्द्रेणध्वामृत्तूर्ये प्रोक्षदास्ता विष्णवे नमः विष्णोस्तु भवति देवेभ्यः विष्णोस्तु भवति श्रुतासि घृतासि ध्रुवासि धारणासि वानस्पत्यो देवेभ्यः सन्दस्वा ब्रह्मन् नभः प्रणेष्यामि यजमानवादं मिच्छा प्रणयज्ञं देवतावध्यतन्नागस्तुष्टे यजमानोऽस्तु सप्तर्षीणागं सुतामित्रलगस्तत्रिवं यज्ञं यजमानच्छधेहि ओम प्रणय सोमाप प्रणेष्यामि यजमानवादं मिच्छा प्रणयज्ञं देवतावध्यतन्नागस्तुष्टे यजमानोऽस्तु सप्तर्षीणागं सुतामित्रलगस्तत्रिवं यज्ञं यजमानच्छधेहि ओम प्रणय तो वह प्रणेतु सवः प्रणेत्वापो देवी प्रणयानि यज्ञं सुखं साधयन्तनः इदं मदन्तेः गतपुष्टापदागसहस्रभोषमयजमान्यञ्चति दक्षप्रदो ब्राह्मण तीर्थेन प्रजात्मावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोमावाहयामि सोमावाहयामि अग्निशोमावाहयामि प्रजात्मावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसुनावाहयामि मरुतमावाहयामि रुद्राणावाहयामि अपस्पृश्य ओम श्री महाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षस्वामावाहयामि उपासनयज्ञमावाहयामि यज्ञदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिष्ठनपान्द्राष्टनपाग्नेष्टनपा सोमाष्टनपाग्नेष्टनपामि सोमाष्टनपाग्नि सोमाहाभ्याष्टनपां प्रजापतिष्ठनपां ब्रह्मणेष्टनपा इन्द्राष्टनपामि वसुभ्योष्टनपां मरुद्भ्योष्टनपां रुद्रेभ्योष्टनपामि अपस्पृश्य ओम श्री महाविष्णवेष्टनपां मित्राष्टनपां वृणाष्टनपामि आदित्येभ्योष्टनपां सभ्याष्टनपां पूष्णेष्टनपां कक्षाष्टनपामि कक्षदेवसमाष्टनपामि औपासनयज्ञाष्टनपामि ज्ञेतिष्वेभ्यो देवेभ्योष्टनिर्पामि सर्वदेवेभ्योष्टनिर्पामि आज्यं त्रिपुतिश्रियामि चरं त्रिपुतिश्रियामि अग्ने ज्योतिषि समितस्य स्वाहा अमृतं सुवारणमसि अन्तर्दमृक्षान्तर्धारातयः प्रतिष्ठारक्षप्रतिष्ठारातयः चिक्पतिस्वाप्ना त्वच्छद्रेण पवित्रेण वसोत् सूर्यसरस्मै स्वाहा वाक्पतिस्वाप्ना त्वच्छद्रेण पवित्रेण त्वच्छद्रेण पवित्रेण वसोत् सूर्यसरस्मै स्वाहा मूलाग्राभ्यां तस्पकेत्वा अध्यक्ष चरुभिः अक्षताद्वरिभिरिमामे ज्ञतिगादेन ईशानायन्मा ब्रह्मणेन्मा सोमायन्मा अग्नेन्मा जातवेसेन्मा सोहोसेन्मा अविरप्रसेन्मा पंक्तिरासेन्मा सर्पणेन्मा वैश्वानरायन्मा अग्निपुरुषायन्मा ऐदेन्मुनिस्वा सरस्तेन्मुनिस्वा देवतप्रसवा षष्टिशतसहस्राणि तमक्षमर्भदमानया ऐन्द्येत्मा आत्मा जातवेदस्तेनेद्वत्सवते जयत्वदयजास्वान् प्रजापतिब्रह्मोत्सेनान्नाद्येन अस्मिन् उपासनाकुण्डे ब्रह्मन् समुद्धम् आधास्य अधस्वासमेधे स्वाहा वायुयादाग्नेयान्तं प्रजापते स्वाहा नित्यादेशानान्तं इन्द्राय स्वाहा अग्ने स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापते स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपस्पृश्य ओम श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अस्यभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षे सोमाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञदिश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिगार्याचरमसावित्र्याव्यातिर्ज्योति ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुवस्व स्वाहा एतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्तेन मुखस्थाः देवसविता प्रासावीः ओम भूतिभुरक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सर्माङ्गम् आघार होमान्ते सर्वन्तर्विद्यातृनाथ प्रास्तात् तमतो देवादिवैष्णवं मोक्षे ऐतेन मुनिस्वा हनुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवतपस्वा ओम मतो देवाहुन्द्रतो विष्णुचक्रमे पृथिव्या सप्तसां स्वाहा इदं विष्णुचक्रमे धानदेवदं समूढमस्वागं श्रेय स्वाहा त्रीणिचक्रमे विष्णुगोपादाभ्याधर्मान् धारयन् स्वाहा विष्णोः कर्माणि वसेतो व्रतानि वससि इन्द्रस्य सखा स्वाहा तद्विष्णोः परमं पदं सदा संसूर्यः दिवीयवचक्षरादग् स्वाहा तद्विप्रासो पुण्यवोचार्ध्रभागं तत्सविन्दते विष्णोर्यत्परं पदग् स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुव स्व स्वाहा ऐतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्तेन मुखस्थाः देवसविता प्रासावीः आरा
ನಾರಾಯಣ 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 ನೀ ನಾಮಮೇ ಗತೀಕ ನಾರಾಯಣ నీ నామమే గతీక కోరికలు మాకు కొనసాగుటకు నారాయణ నీ నామమే గతీక కోరికలు మాకు కొనసాగుటకు నారాయణ నీ నామమే గతీక కోరికలు మాకు కొనసాగుటకు నారాయణ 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 పై ముందట భవజలధి పై ముందట భవజలధి దాపు వెనుక చింతాజలధి పై ముందట భవజలధి దాపు వెనుక చింతాజలధి చాపలము నడుమ సంసార జలధి చాపలము నడుమ సంసార జలధి తేపయేది ఇవి తెగనీదుటకు చాపలము నడుమ సంసార జలధి తేపయేది తస్యాః అగ్నిభాజేవమాః మోదః ప్రమోద ఆనందః ముష్కయోర్నిదస్వః కృత్యైవ కామ్యస్తు తృప్యాణి దక్షిణానాం ప్రతిగృహే घृणाहि घृतवती सवितराधिपत्यैः पयसु तीरन्तिराशानोऽस्तु ध्रुवादिशां विष्णुपत्निघोरास्येषानासातो यामनोता बृहस्पतिर्मातरिस्रोतवायुः सन्धुवानावाता अधिनो गृह्णन्तु इष्टम्बो दिवो वरुणः पृथिव्या अस्येषानां जगतो विष्णुपत्नी श्रोतस्मार्तादिकं कर्म निखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विघ्नसे नमः श्रुतिस्मृतिनिधि पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तिदकं शुद्धं वन्दे श्रीविघ्नोर्नवम् अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिशक्त्या भ्रियमाणस्य महाजलौघस्य मध्ये परिभ्रमाणानाम् अनेककोटिब्रह्माण्डानां एकतमे पृथिव्यप्तेजो वायुवाकाशाहङ्कारमदव्यक्ताख्य सप्तावर्णीरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह कुर्मानन्दाष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सुतल नितल प्रतल महातल सातल तल अतल सप्तपातालाक्ष सप्तलोकानां ऊर्ध्वभागे भूलोक भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षड्लोकानां अधोभागे महानारायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामनकुमुदाञ्जन पुष्पदन्तसार्वभौम सुप्रतीकाख्य अष्टदिग्दण्डसुण्डादण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षावती सिन्धुमती गन्धवत्तिलकावती शोभती इत्यष्टदेवपुरी विराजिते इन्द्राग्नि यवनिर्ति वरुणवायुकुबेरीशानाख्य अष्टलोकपालकपरिपालिते लोकालोकजलवलयिते लवणेक्षुसुरासर्पितधिक्षीरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षक्रौञ्च सकलान्वलिपुष्कराकाख्य सप्तद्वीपद्वीपते माहेन्द्रमले सह्यदृक्तमदृक्तमद्विन्द्यपर्यात्राख्य सप्तकुलपर्वतविराजिते भारतं पुरुषहारी लावृतभद्राश्वकेतुकमालकरमणक कुर्वर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोवराकार 50 कोटियोजना विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे
ದಂಡಕಾರಣ್ಯೇ ಪ್ರಜಾಪತಿ ಕ್ಷೇತ್ರೇ ಕರ್ಮಭೂಮೌ ಅವಂತಿ ಕುರುಕ್ಷೇತ್ರಾದಿ ಭೂಮಧ್ಯರೇಖಾಯಾಃ ಪೂರ್ವದಿಗ್ಭಾಗೆ ಶ್ರೀ ಆದಿವರಾಹ ಕ್ಷೇತ್ರೇ ಮಮ ಅನೇಕ ಜನ್ಮಸು ಹೇ ಜನ್ಮನಿ ಚ ಏತಕ್ಷಣಪರ್ಯಂತಂ ಬಾಲ್ಯಯೌವನಕೌಮಾರವಾರ್ಧಿಕೇಷು ರಹಸಿ ಪ್ರಕಾಶೇ ಚ ಆವೃತ್ತ ಅನಾವೃತ್ತ ಮಹಾಪಾತಕಾದಿ ಸಮಸ್ತ ದುರಿತಕ್ಷಯಾರ್ಥಂ ದಶಪೂರ್ವೇಷಾಂ ದಶಾಪರೇಷಾಂ ಮತ್ವಂಸ್ಯಾನಾಂ ಮಾತೃವಂಸ್ಯಾನಾಂ ಸರ್ವೇಷಾಂ ಪಿತॄಣಾಂ ಕುಂಭೀಪಾಕಲೋಹಿತಧಾಮ ಸಂಘಾತಪಕಾಲಸೂತ್ರಾದಿ ವಿವಿಧೇಭ್ಯೋ ಮಹಾಘೋರೇಭ್ಯೋ ನರಕೇಭ್ಯಃ ಉತ್ತೀರ್ಯ ತಲೈಶ್ವರ್ಯಮಂಡಲಪರ್ಯಂತಂ ಕೃತರಾಶೇರ್ವರ್ಷಾಸ್ತ್ರಾವಸಾನೆ ಏಕೈಕತಿಲಾಪಕರ್ಷಕ್ರಮೇಣ ಸರ್ವರಾಷ್ಟ್ರಪಕರಸಂಹಿತಕಾಲೆ ಶ್ರೀಹರಿಲೋಕೆ ನಿವಾಸಿದ್ಧ್ಯರ್ಥಂ ತ್ರಿಗ್ನೀಕೃತ ಅಗ್ನಿಷ್ಠೋಮ ಅತಿರಾಪ್ತಾಪ್ತೋರ್ಯಾಮ ಶಾಂತವನವಾಜಪೇಯ ಪೌಂಡರಿಕಾಶ್ವಮೇಧಾದಿ ಶತಕೃತ ಪುಣ್ಯಫಲಾವಾಪ್ತ್ಯರ್ಥಂ ಆಮೋದ ಪ್ರಮೋದ ಸಂಮೋದ ವೈಕುಂಠಾಖ್ಯಲೋಕೇಶು ಸಾಲೋಕ್ಯ ಸಾರೂಪ್ಯ ಸಾಮೀಪ್ಯ ಸಾಯುಜ್ಯ ಚತುರ್ವೇದ ಮೋಕ್ಷಫಲಸಿದ್ಧರ್ಥಂ ಪರವ್ಯೂಹವಂತರ್ಯಾಮಿತ್ಯಾವತಾರಸ್ವರೂಪಋಣೈಃ ಭೃಗ್ವಾದಿಭಿರ್ಮನ್ವಾದಿಭಿರ್ದಿವ್ಯವಶಿಷ್ಟಾದಿತ್ಯಗುಹ ಕನ್ಯಾದಾನಕಲ್ಪೋಕ್ತ ಕನ್ಯಾದಾನ ಮಹಾದಾನಂ ಕರಿಷ್ಯೇ ಅಸ್ಯ ಶ್ರೀಮದಾದಿ ನಾರಾಯಣಸ್ಯ ಅನೇಕಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕಸ್ಯ ಅನಂತ ಕಲ್ಯಾಣ ಗುಣಗಣಗಾಂಭೀರ್ಯಸ್ಯ ದಿವ್ಯಮಂಗಲ ವಿಗ್ರಹಸ್ಯ ಶಂಖಚಕ್ರ ಗದಾ ಪದ್ಮಾಂಕಿತ ಕೋಟಿ ಸೂರ್ಯ ಪ್ರಕಾಶಕಸ್ಯ ಶ್ರೀಮತೋ ವೈಕುಂಠ ನಾಯಕಸ್ಯ ಶ್ರೀಮತ್ ವೈಖಾನಸ ಆಗಮೋಕ್ತ ಪ್ರಕಾರೇಣ ಆಂಗಿರಸ ಬೃಹಸ್ಪತ್ಯ ಭಾರದ್ವಾಜ ತ್ರಯಾರ್ಷೇಯ ಪ್ರವರಾನ್ವಿತ ಭಾರದ್ವಾಜ ಗೋತ್ರೋದ್ಭವಸ್ಯ ಪರವ್ಯೂಹವಂತರ್ಯಾಮಿ ಅರ್ಚಾವತಾರ ರೂಪಸ್ಯ ಶ್ರೀ ಮಹಾವಿಷ್ಣೋಃ ಪರಬ್ರಹ್ಮಣೋನ್ನಪ್ತ್ರೇ ಆಂಗಿರಸ ಬೃಹಸ್ಪತ್ಯ ಭಾರದ್ವಾಜ ತ್ರಯಾರ್ಷೇಯ ಪ್ರವರಾನ್ವಿತ ಭಾರದ್ವಾಜ ಗೋತ್ರೋದ್ಭವಸ್ಯ ಜಗತ್ಕಾರಣಭೂತಸ್ಯ ಮೂಲಪ್ರಕೃತಿ ಸ್ವಕೀಯಮಾನಸ್ಯ ತ್ರಿಗುಣಾತ್ಮಕಸ್ಯ ಗುಣತ್ರಯ ಕರ್ಮಣೋ ಖ್ಯಾತಿವಶಾದಿ ಉತ್ಪತ್ತಿಸ್ಥಿತಿಲಯ ಕಾರಣಭೂತಸ್ಯ ಶ್ರೀ ಮಹಾವಿಷ್ಣೋಃ ಪರವಾಸುದೇವಶರ್ಮಣಃ ಪೌತ್ರಾಯ ಆಂಗೀರಸ ಬೃಹಸ್ಪತ್ಯ ಭಾರದ್ವಾಜ ತ್ರಯಾರ್ಷೇಯ ಪ್ರವರಾನ್ವಿತ ಭಾರದ್ವಾಜ ಗೋತ್ರೋದ್ಭವಸ್ಯ ಸಮಸ್ತ ದೇವತಾಗಣ ನಿಕುಟ ಮಕುಟ ಮಣಿಗಣ ವಿಜೃಂಭಿತ ಪಾದಾರವಿಂದಸ್ಯ ಶ್ರೀ ಮಹಾವಿಷ್ಣೋಃ ಆದಿನಾರಾಯಣ ಶರ್ಮಣಃ ಪುತ್ರಾಯ ಆಂಗೀರಸ ಬೃಹಸ್ಪತ್ಯ ಭಾರದ್ವಾಜ ತ್ರಯಾರ್ಷೇಯ ಪ್ರವರಾನ್ವಿತ ಭಾರದ್ವಾಜ ಗೋತ್ರೋದ್ಭವಾಯ ಭಕ್ತಲೋಕ ಪರಿಪಾಲನಾಯ ಕಿರೀಟಹಾರ ಕೇಯೂರ ದಿವ್ಯಾಭರಣಭೂಷಿತಾಯ ಕೌಸ್ತುಭಾಲಂಕೃತಾಯ ದಿವ್ಯಪೀತಾಂಬರಧರಾಯ ನಿಜಾವತಾರಾಯ ಸ್ವರ್ಣಗರುಡವಾಹನಾರೂಢಾಯ ಅಚಿಂತ್ಯ ದಿವ್ಯಾದ್ಭುತ ನಿತ್ಯಯೌವನ ಸ್ವಭಾವಲಾವಣ್ಯ ತೇಜೋ ರತ್ನಾಕರಾಯ ಅಖಿಲ ಶಾಖಾಧ್ಯಾಯಿನೋ ಶ್ರವಣ ನಕ್ಷತ್ರೇ ಮಕರ ರಾಸು ಜಾತಾಯ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಸ್ವಾಮಿ ಪರಬ್ರಹ್ಮಣೇ ವರಾಯ ಋಗ್ಯಜುಸ್ಸಾಮಧರ್ವಣ ಸಕಲ ವೇದಾಧ್ಯಾಯಿನೀಂ ಭಾರ್ಗವಚ್ಯವನಾಪ್ನುವಾನ ಔರ್ವ ವೈದುಲ ಪಂಚಾರ್ಷೇ ಪುರಾಣಿತ ಭಾರ್ಗವಸಗೋತ್ರೋದ್ಭವೀಂ ಸರ್ವಾಲಂಕಾರವದೀಂ ಸುರಾಂಗಣ ಸಂಸೇವಿತ ಪಾದಾರವಿಂದಾಂ ಶ್ರೀ ಮಹಾವಿಷ್ಣೋಃ ವಕ್ಷಸ್ಥಲ ನಿವಾಸನೀಂ ಅನಂತಗುಣಾತ್ಮಿಕಾಂ ಭೃಗೋ ಸಂಕಲ್ಪತನಿಯಾಂ ಭಾರ್ಗವೀಂ ಉತ್ತರ ಫಲ್ಗುಣಿ ನಕ್ಷತ್ರೇ ಕನ್ಯಾ ರಾಸು ಜಾತಾಯಾಂ ಶ್ರೀ ಶ್ರೀದೇವಿ ನಾಮ್ನೀಂ ಇಮಾಂ ಕನ್ಯಾಂ ಋಣೀದ್ವಮೇ ದಾಸ್ಯಾಮಿ ಋಗ್ಯಜುಸ್ಸಾಮಧರ್ಮಣ ಸಕಲ ವೇದಾಧ್ಯಾಯಿನೀಂ ಕಾಶ್ಯಪ ಆವತ್ಸಾರ ನೈಧ್ರವತ್ರಯಾರ್ಷೇ ಪುರಾಣಿತ ಕಾಶ್ಯಪ ಗೋತ್ರೋದ್ಭವೀಂ ಸರ್ವಾಲಂಕಾರವದೀಂ ಸುರಾಂಗಣ ಸಂಸೇವಿತ ಪಾದಾರವಿಂದಾಂ ಶ್ರೀ ಮಹಾವಿಷ್ಣೋಃ ಅತ್ಯಂತ ಮನೋಹರೀಂ ಕಶ್ಯಪ ಪ್ರಜಾಪತೇಃ ಸಂಕಲ್ಪತನಿಯಾಂ ಕಾಶ್ಯಪೀಂ ರೇವತಿ ನಕ್ಷತ್ರೇ ಮೀನರಾಸು ಜಾತಾಯಾಂ ಶ್ರೀ ಭೂದೇವಿ ನಾಮ್ನೀಂ ಇಮಾಂ ಕನ್ಯಾಂ ಋಣೀದ್ವಮೇ ದಾಸ್ಯಾಮಿ ಕನ್ಯಾಂ ಕನಕಸಂಪನ್ನಾಂ ಕನಕಾಭರಣೇರುತಾಂ दास्यां विष्णुवेदुभ्यं ब्रह्मलोकं जिगीर्ष्य सालंकृतां मां साध्वीं सुशीलाय सुमेधसे प्रेतोऽहं प्रयच्छामि सर्वकाम्यार्थसिद्धये विश्वम्भरा विश्वरूपा साद्गुण्य सर्वदेवता इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानसमुहूर्तोऽस्ति भवन्तु महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु
प्रजापतिस्तमगं राजा नमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथ सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेतपश्यत सौभाग्यमत्वै दत्त्वायाधास्तं विपरेतन श्रिये जातश्रियानर्याय श्रियम्बजो चरितृभ्यो दाति श्रियम्बसानामृतत्तमाजन् भवन्ति सत्यासमिधां दद्रौः माङ्गल्यं तन्तनानेन लोकरक्षणहेतवे कण्ठे भद्रामि शपगे रक्षत्वं भुवनत्रयं श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तु महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु प्रजापतिस्त्वामगं राजा नमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री सुमङ्गलीर्यं मधुरिमागुं समेतपश्यत सौभाग्यमत्वै तत्त्वायाधास्तं विपरेतन मेधिनी देवी वसुन्धरा स्यात् सदा देवी वासुवी ब्रह्मवर्चः पितॄणां श्रोत्रञ्जक्षुर्मणः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु तदेकं राजा मनधामधे गोस्त्रीपुत्रमनोरधात् स्वाहा मामग्निस्त्राताङ्गारभत्यप्रजामचतुर्मुखपाशात् तदेकं राजा मनधामधे गोस्त्रीपुत्रमनोरधात् स्वाहा एवं मे वर्णस्देवत्वाजं दयात्वमस्राजगे स्वाहा तत्त्वाजां ब्रह्मणामन्तमानस्ताशाः स्तेजमानोभिर्भिः अहेडमानवर्णेह बोद्धर्षं समान आयु प्रमोषे स्वाहा तन्नोऽग्ने वर्णस्य विद्वान् देवस्य डवयाश्रेष्ठाः यजुष्ठो मलितमसो जानो विश्वात्वेषां च प्रमुच्य स्वाहा तत्तन्नोऽग्ने मभूति नेतुस्वास्याप्सोऽभिष्टौ अभयक्षणो वर्णं मृगानो वेहेन्द्रिं सुहो नेतु स्वाहा तमग्ने अयास्यासन्मन्सायतः अयासन् हव्यमुचेयानो देवे जगु स्वाहा ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वाहा अयतेन मुखस्थाः नुतेन मुखस्थाः सरस्तेन मुखस्थादेवदप्रासाभिः ॐ भूतिविरक्तिष्ठायामस्यां श्रीनिवासस्वानो वैवाहि गोचकर्माङ्गं लाजहोमं होष्य तेन मुनिस्वानं तेन मुनिस्वा सरस्तेन मुनिस्वा देवसवितपस्वा इमां लाजानपि आज्यं विहार्य इमां लाजान् नाउपामे समृद्धिकरणान् मम तुजन्त संवरणां सदग्निरणमन्यतां यन्नारिबब्रूते अग्नौ लाजान् अपन्ति दीर्घायुरस्तुरेपतिरेधन्तां ज्ञातयो मम स्वाहा
उदायुषा स्वायुषोदो हृदयनागमृतेनोत्तर्जन्यस्य सुष्मेणो दस्तामुदागम् अनु विश्वावदत्वयाव्यं धारावधन्या इव अतिगाहे महेतिशः इमां राजानवपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्वब्रूते अग्नो राजानवपन्ति दीर्घायुरस्तरेवतिरेदन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदो हृदयनागमृतेनोत्तर्जन्यस्य सुष्मेण दस्तामुदागम् अनु विश्वावदत्वयाव्यं धारावधन्या इव अतिगाहे महेतिशः इमां राजानवपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यबब्रूते अग्नो राजानवपन्ति दीर्घायुरस्तरेवतिरेदन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदो हृदयनागमृतेनोत्तर्जन्यस्य सुष्मेण दस्तामुदागम् अनु विश्वावदत्वयाव्यं धारावधन्या इव अतिगाहे महेतिशः ओम स्वाहा ओम भूर्भुवः स्वाहा तेन मुखस्था सरस्तेन मुखस्था देवदत्त प्रासा वीहि ओम भूतिवृत्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं राजहमान्ते सर्वं त्रिभुजातनाथ प्रयास्तान् ततो देवादिविष्णुं होष्ये ऐतेन मनस्वा सरस्तेन मनस्वा दिव्यतपस्वा ओम मतो देवावन्तनुत विष्णुचक्रमेव दिव्या सप्तां विस्वाहा इदं विष्णुचक्रमे त्रिधानि देवतं समूढमस्वां श्रेय स्वाहा त्रीणि पदाभिचक्रमे विष्णुर्गोपादाभ्यः ततो धर्मान् धारयन् स्वाहा विष्णोः कर्माणि प्रसिद्धोः प्रधानस्य इन्द्रस्य जसखा स्वाहा तद्विष्णोः परमं पदं सदा संसूर्यः दिव्यवचक्षरातग् स्वाहा तद्विप्रासो पुण्यवोचार्ध्रभागं दत्सविन्दते विष्णोर्यत्रं पदग् स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम सु स्वाहा ओम भूर्भुवः स्वाहा ऐतेन मुखस्था सरस्तेन मुखस्थाः देवसवितः प्रासा वीहि ओम भूतिवृत्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलतं पृष्ठातन्त्रं करिष्ये तेन मनिस्वा सरस्तेन मनस्वा देवदप्सवा यदस्य कर्मणोतिरितं ध्यानमिहाकर्मग्निसृष्टार्थं करोतु स्वाहा अग्नेः सृष्टकृते स्वधावतावतेन कामानः समुद्रत्रे स्वाहा अग्ने स्वाहा अग्ने नदाय स्वाहा अग्ने नवदे स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो दत्ताभ्य स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानाष्टं देवतमस्मै स्वाहा अग्नेः सृष्टकृते स्वाहा वास्तुपदे नमो वास्तुपदे स्वाहा यन्मात्मनः मिन्दाभूति अग्निस्तुतनरः जातवेदाभिषिच्य स्वाहा पुनरग्निश्चक्षुरात् पुनरिन्द्र बृहस्पति पुनर्म्याश्वाजं चक्षात्मक्षो स्वाहा इष्टेभ्य स्वाहा वचनिष्ठेभ्य स्वाहा भेषन्दुष्टे स्वाहा निष्कृत्ये स्वाहा द्योराध्ये स्वाहा देवीभ्य स्वाहा तनूभ्य स्वाहा वृद्धे स्वाहा समृद्धे स्वाहा सरसमृद्धे स्वाहा आश्रायुतमत्याश्रायुतमषट्कृतमतिनोक्तञ्चेग्ने अतिरिक्तं कर्मणो यच्छेनमग्नपर्वान् पुण्यतिकल्पयन् स्वाहा कृता देवान् स्वाहा यथोशधीमे स्वाहा समिधस्तेजस्तेजमयदे स्वाहा यमस्धीमे त्यर्मभाय स्वाहा सुरधीमे चक्षुर्मभाय स्वाहा सोमसधीमे चित्तमे भाय स्वाहा वायोधीमे प्राणान्मे भाय स्वाहा ब्रह्मणोधीमे बुद्धिमे भाय स्वाहा सप्तते अग्नि समिध सप्तविश्वा सप्ते सप्ताम प्रियाणि सप्तहोत्रा सप्तात्वायन्ति सप्तयोनिरावृण स्वागतेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं देवर्भुक्तं पृथिवीभुक्तं वोषधि वनस्पतिगन्धर्वास्य च भुक्तम् अग्निर्जीर्णं वेदिर्जीर्णं देवर्जीर्णं पृथिवीजीर्णं वोषधि वनस्पतिगन्धर्वास्य च जीर्णग् स्वाहा समन्तां भविषा उतेन समादित्यैर्वसुभिस्समृद्भिः समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छति यत्स्वाहा सप्तते अग्ने समिधः सप्तविश्वा सप्तदश सप्ताम प्रियाणि सप्तहोत्रा सप्तधात्वायन्ति सप्तयोनिरावृणस्वागतेन स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो देवस्त्रिपदो बुद्धिस्त्रिपदो ब्रह्माद्यास्त्रिप्यन्तां वशुन्दराश्री ज्योत्यन्तां दक्षप्रदा महाप्रदामः साक्ष्यमस्तत्रिप्यन्तां तेन मुखस्थास्तेनमुखस्थाभिः पवित्रमसि पवित्रं मे भूया स्वाहा पूर्णमसि पूर्णं मे भूया स्वाहा सत्सन्मे भूया स्वाहा राचाः देवार्पिता मात्यन्तां दक्षता सर्वान् समूष्य ग्रन्थिं विसृज्य अद्भ्यः प्रोक्ष्य आप्यायन्त्वामिति जुहोति आप्यायन्त्वा पवोषदेवमृदां वृषदेश्च दिवं गच्छ ततो नो वृष्टिमेर्य स्वाहा शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्भूतिः
आदित्यः सोमो नमः त्र्यायुषं जमदग्नेः कस्यवत्सत्र्यायुषं तद्देवानां त्र्यायुषं तन्मे अस्तु त्र्यायुषं दीर्घायुत्वाय बलाय शताय शतं च वर्तते त्र्यायुषम् दीर्घायुत्वाय बलाय शताय शतं च वर्तते त्र्यायुषम् आपोहिष्ठामयो भवस्तानं ऊर्जे साधना महेरणा इत्युक्ते भागे मात्रः तस्मारङ्गमावो शिक्ष्या जन्मधा आपो जनेधा जनः यत्तेऽग्ने देयस्वेनाहं देयस्वे भूयासमृत्येऽग्ने वर्चस्वेनाहं वर्चस्वे भूयासं मयि मेधां मयि प्रयां मयि अग्निस्तेजो दातु मयि मेधां मयि प्रयां मयि इन्द्रियेन्द्रियं दातु मयि मेधां मयि प्रयां मयि सूर्योद्भ्राजो दातु सूर्यन्द्रिये उदगान् मातो नमः समाभ्रवरोहिताक्षसूर्योपसन्मसापनातु ओं च मे सदश्च मे ज्ञपते नमश्च यत्ते हे ज्ञानं तस्मै दिरुक्तं तस्मै ते नमः बालकदम्बा च दम्बा सते नम्बा पुष्पै नम्बा होत्रे नम्बरतारभाग्ये जातवेचे भगवान् पञ्चरितवो नमः कायेन वाचां दीर्वारुद्यात्मना वा प्रतिस्वभावात् करोमि यद् सकलं परस्मै श्रीमन्नारायणाय समर्पयामि ब्रह्मणे नमः सोमाय नमः यथास्थानं प्रवेशयामि अग्निपुरुषाय नमः आज्ञोपहारं निवेदयामि अग्निपुरुषाय नमः आज्ञोपहारं निवेदयामि शिरोपहारं निवेदयामि अग्निम् आदित्यं प्रवेशामि सर्वं श्रीभूनिलासमे श्रीनिवासार्पणमस्तु।
పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి. ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि. हरे वेङ्कटेश प्रसीद प्रसीद. प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ.